दशतनयोऽथ मनोस्तनूजान् लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघा दैत्यं सहस्रकवचं कवचैः परिहितं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटमुं न्यहतां सलीलम् चरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रमं मध्यवात्सिः शक्रोऽथ देशमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम् कामो वसन्तमलयानिलबन्धुशाली विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीरुस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्त सुराङ्गनावो मन्मानसं त्विहजुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितः कातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमले किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्वर्वासि गर्वशमनीं पुनरुर्वशीं दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारा तत्त्वतोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोऽन्धो शान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वुं यज्ञे च वैरपिशुने स्वसुतां व्यमानी क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षो देवप्रसादितः रादथ लब्ध